संस्कृताय नमो नमः। मम नाम रेणु झा, अंशकालिक सहायक प्राचार्य नागार्जुन उमेश संस्कृत महाविद्यालयः। अहं तत्रैव शिक्षकोऽस्मि। साहित्यविषये अद्य शास्त्री प्रथमखण्डस्य छात्रानुशीर्षकः यदा साहित्यकार पुत्र शक्तिग्रहं मन्यन्ते पुत्र नेति यथा शास्त्रं वर्णयत्। उत्तरं की ओर अहं प्रवेशं करोमि। यथा ननु शब्दाः चतुर्विधाः: जातिशब्दाः, गुणशब्दाः, क्रियाशब्दाः, द्रव्यशब्दाश्च। अर्थात् प्रथम जातिशब्दाः, द्वितीय गुणशब्दाः, तृतीय क्रियाशब्दाः, चतुर्थ द्रव्यशब्दाश्च यदृच्छा। चतुष्टयी शब्दानां प्रवृत्तिरिति च भाष्यं। तत्र गोपिण्डादिषु गोत्वादिका जातिः। वस्तुधर्मः द्विविधः, एकः सिद्धः, अपरः साध्यः। तत्र विशेषाधान हेतु सिद्धो वस्तुधर्मः गुणशब्दः यथा शुक्लः, साध्यो वस्तुधर्मः पाकादिक्रियारूपः तुल्योपरिधारणात् अधः श्रणपर्यन्त पूर्वापरि भावरूपः इत्यादि। द्रव्यशब्दस्तु यदृच्छा शब्दः यथा हरिहरडित्थ द्रवित्थादयः। एतेषु शब्देषु मध्ये बालः उत्तमवृद्धवाक्य स्मरणपूर्वक मध्यमवृद्धप्रवृत्ति मुपलभ्य कुत्र संकेतग्रहं करोति इति चेत् श्रूयतां प्रश्नवाचकचिह्न। यथा एषु चतुर्षु उपाधिषु संकेतो गृह्यते, न व्यक्तो व्यक्तो संकेतग्रह स्वीकारे अनन्त्यं व्यभिचारश्च स्यात्। अयमर्थः उपाधिषु शक्तिग्रह स्वीकारे एकस्मिन् गवि शक्तो गृहीतायां सर्वत्र कार्यं चलति। यदा सामान्यलक्षण सन्निकर्षेण सर्वेषां बोधश्च भवति। यदि व्यक्तो शक्तिग्रहः स्वीक्रियते तदा अयं प्रश्नः जागर्ति यत् एकस्यां व्यक्तो शक्तिग्रहो भवति उत सर्वस्यां। तत्र न प्रथमः पक्षः अनन्तशक्ति कल्पना गौरवात् एकत्र शक्तिग्रहे अपरत्र उपस्थित्यभावात् यदा शाब्दबोध एव न स्यात्। पदार्थोपस्थितौ च शक्तिग्रहस्य कारणत्वात् इति न च एकस्यां व्यक्तौ शक्तिग्रहे अन्यासां शक्तिग्रहं विनैवोपस्थिति रीतिवाच्यं। शक्तिग्रहं बिना पदार्थोपस्थितौ स्वीकृतायां कारणाभावे कार्योत्पादरूप व्यभिचार दोषापातो भविष्यति। यदा एवंच गोशब्देन अश्वादीनामुपस्थितिरपि स्यात्। अतो न प्रथमः नापि द्वितीयः भूत भविष्यद वर्तमानानां समस्त व्यक्तीनामेकस्मिन् काले अनुपस्थितानात् शक्तिग्रहा संभवदिति इति दिक्। यथा शैवास्थली यत्र विचिन्वता त्वां भ्रष्टं मया नो पुरमूर्ध्य भोयं। सैषा स्थली यत्र विचिन्वता त्वां भ्रष्टं मया नो पुरमेकमूर्ध्याम्। अदृश्यतत्त्वचरणारविन्द विश्लेषदुःखादिवबद्धमौनम्। बालावलेपादधुनापि पूर्वत् प्रवाद्यते तेन जगज्जगीषुणा।
सतीव योऽसीत् प्रकृतिश्च निश्चला पुमां समाभ्ये